सत्पथाचाराय नमः। प्राणदाय नमः। प्रणवाय नमः। पणाय नमः। प्रमाणाय नमः। प्राणनिलयाय नमः। प्राणभूताय नमः। प्राणजीवनाय नमः। तत्त्वतत्त्वविदेत्कात्मताय नमः। जन्म मृत्यु जरातिगाय नमः। भूर्भुवः स्वस्तस्ताराय नमः। सविताय नमः। प्रपितामहाय नमः। यज्ञे नमः। यज्ञपतिर्यज्ञाय नमः। यज्ञांगो नमः। यज्ञवाहनाय नमः। यज्ञभृदाय नमः। यज्ञकृदाय नमः। यज्ञै नमः। यज्ञभुगाय नमः। यज्ञसाधनाय नमः। यज्ञान्तकृदाय नमः। यज्ञगुह्यमन्नमन्नादनाय नमः। आत्मयोन्यै नमः। स्वयं जातवे नमः। वेकनाय नमः। सामगायनाय नमः। देवकीनन्दनाय नमः। सास्तष्टाय नमः। क्षितिशाय नमः। पापनाशाय नमः। सङ्गभृन्नन्दक्यै नमः। चक्रीसार्गधन्वायै नमः। गदाधराय नमः। रथाङ्गपाणिरक्षोभ्याय नमः। सर्वप्रहरणायुधाय नमः। सर्वप्रहरणायुधाय नमः। ॐ हरिः ॐ विष्णोरराटमसि विष्णोः स्नपतिस्तु विष्णोः स्युरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णो वेत्वास्ति विष्णवे नमः। स्वाहा। ॐ नमो भगवते वासुदेवाय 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 स्वाहा। पवनतनय संकट हरण मंगलमु राम लखन सीता सहित हृदय बसहु सुर भूप स्वाहा। अतुलित बलधाम हेम शैलावदेयं धनुजवन किसानुं ज्ञानिनामग्रगण्यं सकल गुण निधानं वानराणामधीशं रघुपति प्रिय भक्तं वातजातं नमामि स्वाहा। बोलिए नारायण भगवान जय हो। ॐ हरिः ॐ श्रीमन्महागणाधिपतये नमः। बोले पितृदेवता महाराज की जय। सभी अपने पितरों के निमित्त ध्यान करते हुए आहुति प्रदान करेंगे। स्वाहा बोलेंगे। श्री राधे। बोलिए स्वाहा बोलते हुए आहुति प्रदान करेंगे अपने पितरों के निमित्त। हे पितृदेवता महाराज, हम आपके निमित्त आहुति प्रदान कर रहे हैं, आप इनको स्वीकार करें। ओम देवताभ्यः विश्व महायोगि देवता नमः सुधाये स्वाहाये नित्यमेव नमो नमः। स्वाहा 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 स्वाहा।